Welcome to learning the Bhagavad Gita, chapter 3, text verse number 1 through 14. ओम श्री परमात्मने नमः। अतः तृतीयोऽध्याय कर्मयोग। अर्जुन उवाच ज्यायसि चेत्कर्मणस्ते ज्यायसि चेत्कर्मणस्ते ज्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन मता बुद्धिर्जनार्दन मता बुद्धिर्जनार्दन ज्यायसि चेत्कर्मणस्ते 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 मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे माम् तत्किं कर्मणि घोरे माम् तत्किं कर्मणि घोरे माम् नियोजयसि केशव नियोजयसि केशव नियोजयसि केशव तत्किं कर्मणि घोरे माम् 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 नियोजयसि केशव ज्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे माम् नियोजयसि केशव ज्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे माम् नियोजयसि केशव ज्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे माम् नियोजयसि केशव ज्यायसि चेत्कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे माम् नियोजयसि केशव। Verse number 2. व्यामिश्रेणेव वाक्येन व्यामिश्रेणेव वाक्येन व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे बुद्धिं मोहयसीव मे बुद्धिं मोहयसीव मे व्यामिश्रेणेव वाक्येन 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 बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य तदेकं वद निश्चित्य तदेकं वद निश्चित्य येन श्रेयो हमाप्नुयाम येन श्रेयो हमाप्नुयाम येन श्रेयो हमाप्नुयाम तदेकं वद निश्चित्य येन श्रेयो हमाप्नुयाम
तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् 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 व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् श्री भगवान उवाच वर्स नंबर 3 लोकेस्मिन् द्विविधा निष्ठा लोकेस्मिन् द्विविधा निष्ठा लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ पुरा प्रोक्ता मया नघ पुरा प्रोक्ता मया नघ लोकेस्मिन् द्विविधा निष्ठा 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 पुरा प्रोक्ता मया नघ ज्ञान योगेन सांख्यानां ज्ञान योगेन सांख्यानां ज्ञान योगेन सांख्यानां कर्म योगेन योगिनां कर्म योगेन योगिनां कर्म योगेन योगिनां ज्ञान योगेन सांख्यानां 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 कर्म योगेन योगिनां लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञान योगेन सांख्यानां कर्म योगेन योगिनां लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञान योगेन सांख्यानां कर्म योगेन योगिनां लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञान योगेन सांख्यानां कर्म योगेन योगिनां लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञान योगेन सांख्यानां कर्म योगेन योगिनां वर्स नंबर 4 न कर्मणा मनारंभान न कर्मणा मनारंभान न कर्मणा मनारंभान नैष्कर्म्यं पुरुषोष्णुते नैष्कर्म्यं पुरुषोष्णुते नैष्कर्म्यं पुरुषोष्णुते
न कर्मणा मनारंभान नैष्कर्म्यम पुरुषोष्णुते। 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 न च संन्यसनादेव न च संन्यसनादेव न च संन्यसनादेव सिद्धिं समधिगच्छति। सिद्धिं समधिगच्छति। सिद्धिं समधिगच्छति। सिद्धिं समधिगच्छति। न च संन्यसनादेव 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 सिद्धिं समधिगच्छति। न कर्मणा मनारंभान नैष्कर्म्यम पुरुषोष्णुते। न च संन्यसनादेव सिद्धिं समधिगच्छति। न कर्मणा मनारंभान नैष्कर्म्यम पुरुषोष्णुते। न च संन्यसनादेव सिद्धिं समधिगच्छति। न कर्मणा मनारंभान नैष्कर्म्यम पुरुषोष्णुते। न च संन्यसनादेव सिद्धिं समधिगच्छति। न कर्मणा मनारंभान नैष्कर्म्यम पुरुषोष्णुते। न च संन्यसनादेव सिद्धिं समधिगच्छति। न कर्मणा मनारंभान नैष्कर्म्यम पुरुषोष्णुते। न च संन्यसनादेव सिद्धिं समधिगच्छति। वर्स नंबर 5। नहि कश्चित् क्षणमपि नहि कश्चित् क्षणमपि नहि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्। जातु तिष्ठत्य कर्मकृत्। जातु तिष्ठत्य कर्मकृत्। जातु तिष्ठत्य कर्मकृत्। नहि कश्चित् क्षणमपि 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 जातु तिष्ठत्य कर्मकृत्। कार्यते यवसः कर्म। कार्यते यवसः कर्म। कार्यते यवसः कर्म सर्वैः प्रकृति जैगुणैः। सर्वैः प्रकृति जैगुणैः। सर्वः प्रकृति जैगुणैः। कार्यते यवसः कर्म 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 सर्वः प्रकृति जैगुणैः।
कार्यते यवसः कर्म सर्वः प्रकृति जय गुणै नहि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते यवसः कर्म सर्वः प्रकृति जय गुणै नहि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते यवसः कर्म सर्वः प्रकृति जय गुणै नहि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते यवसः कर्म सर्वः प्रकृति जय गुणै नहि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते यवसः कर्म सर्वः प्रकृति जय गुणै वर्स नंबर 6 कर्मेन्द्रियाणि संयम्य कर्मेन्द्रियाणि संयम्य कर्मेन्द्रियाणि संयम्य कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् य आस्ते मनसा स्मरन् य आस्ते मनसा स्मरन् य आस्ते मनसा स्मरन् कर्मेन्द्रियाणि संयम्य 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 य आस्ते मनसा स्मरन् इंद्रियार्थान् विमूढात्मा इंद्रियार्थान् विमूढात्मा इंद्रियार्थान् विमूढात्मा इंद्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते मिथ्याचारः स उच्यते मिथ्याचारः स उच्यते मिथ्याचारः स उच्यते इंद्रियार्थान् विमूढात्मा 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 मिथ्याचारः स उच्यते कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इंद्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इंद्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इंद्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इंद्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इंद्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते वर्स नंबर 7 यस्त्वेन्द्रियाणि मनसा
यस्त्वेन्द्रियाणि मनसा यस्त्वेन्द्रियाणि मनसा नियम्यारभतेऽर्जुन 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 यस्त्वेन्द्रियाणि मनसा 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 नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् कर्मेन्द्रियै कर्मयोगम् कर्मेन्द्रियै कर्मयोगम् कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते असक्तः स विशिष्यते असक्तः स विशिष्यते कर्मेन्द्रियै कर्मयोगम् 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 असक्तः स विशिष्यते यस्त्वी इन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते यस्त्वेन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते यस्त्वेन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते यस्त्वी इन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते. Verse number 8. नियतं कुरु कर्मत्वं नियतं कुरु कर्मत्वं नियतं कुरु कर्मत्वं कर्मज्यायो यकर्मणः कर्मज्यायो यकर्मणः कर्मज्यायो यकर्मणः नियतं कुरु कर्मत्वं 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 कर्मज्यायो कर्मणः. शरीर यात्रा पीचते शरीर यात्रा पीचते शरीर यात्रा पीचते शरीर यात्रा पीचते न प्रसिद्ध्येद कर्मणः न प्रसिद्ध्येद कर्मणः न प्रसिद्ध्येद कर्मणः न प्रसिद्ध्येद कर्मणः शरीर यात्रा पीचते न प्रसिद्ध्येद कर्मणः
शरीर यात्रा पीचते न प्रसिद्धेद कर्मणः। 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 नियतं कुरु कर्मत्वं कर्म ज्यायो य कर्मणः। शरीर यात्रा पीचते न प्रसिद्धेद कर्मणः। नियतं कुरु कर्मत्वं कर्म ज्यायो य कर्मणः। शरीर यात्रा पीचते न प्रसिद्धेद कर्मणः। नियतं कुरु कर्मत्वं कर्म ज्यायो य कर्मणः। शरीर यात्रा पीचते न प्रसिद्धेद कर्मणः। नियतं कुरु कर्मत्वं कर्म ज्यायो य कर्मणः। शरीर यात्रा पीचते न प्रसिद्धेद कर्मणः। नियतं कुरु कर्मत्वं कर्म ज्यायो य कर्मणः। शरीर यात्रा पीचते न प्रसिद्धेद कर्मणः। Verse number 9. यज्ञार्थात् कर्मणोऽन्यत्र। यज्ञार्थात् कर्मणोऽन्यत्र। यज्ञार्थात् कर्मणोऽन्यत्र। यज्ञार्थात् कर्मणोऽन्यत्र। लोकोऽयं कर्मबन्धनः। लोकोऽयं कर्मबन्धनः। लोकोऽयं कर्मबन्धनः। लोकोऽयं कर्मबन्धनः। यज्ञार्थात् कर्मणोऽन्यत्र। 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 लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय। तदर्थं कर्म कौन्तेय। तदर्थं कर्म कौन्तेय। तदर्थं कर्म कौन्तेय। मुक्त संगः समाचर। मुक्त संगः समाचर। मुक्त संगः समाचर। मुक्त संगः समाचर। तदर्थं कर्म कौन्तेय। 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 मुक्त संगः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र। लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय। मुक्त संगः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र। लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय। मुक्त संगः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र। लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय। मुक्त संगः समाचर। यज्ञार्थात् कर्मणोऽन्यत्र। लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय।
मुक्तसङ्गः समाचर. Verse number 10. सहयज्ञाः प्रजाः सृष्ट्वा. सहयज्ञाः प्रजाः सृष्ट्वा. सहयज्ञाः प्रजाः सृष्ट्वा. पुरोवाच प्रजापतिः. पुरोवाच प्रजापतिः. पुरोवाच प्रजापतिः. सहयज्ञाः प्रजाः सृष्ट्वा. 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 पुरोवाच प्रजापतिः. सहयज्ञाः प्रजा सृष्ट्वा. पुरोवाच प्रजापतिः. सहयज्ञाः प्रजाः सृष्ट्वा. पुरोवाच प्रजापतिः. सहयज्ञाः प्रजाः सृष्ट्वा. पुरोवाच प्रजापतिः. अनेन प्रसविष्यध्वम्. अनेन प्रसविष्यध्वम्. अनेन प्रसविष्यध्वम्. अनेन प्रसविष्यध्वम्. एष वोस्त्विष्टकामधुक्. एष वोस्त्विष्टकामधुक्. एष वोस्त्विष्टकामधुक्. एष वोस्त्विष्टकामधुक्. अनेन प्रसविष्यध्वम्. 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 एष वोस्त्विष्टकामधुक्. सहयज्ञाः प्रजाः सृष्ट्वा. पुरोवाच प्रजापतिः. अनेन प्रसविष्यध्वम्. एष वोस्त्विष्टकामधुक्. सहयज्ञाः प्रजा सृष्ट्वा. पुरोवाच प्रजापतिः. अनेन प्रसविष्यध्वम्. एष वोस्त्विष्टकामधुक्. सहयज्ञाः प्रजा सृष्ट्वा. पुरोवाच प्रजापतिः. अनेन प्रसविष्यध्वम्. एष वोस्त्विष्टकामधुक्. सहयज्ञाः प्रजा सृष्ट्वा. पुरोवाच प्रजापतिः. अनेन प्रसविष्यध्वम्. एष वोस्त्विष्टकामधुक्. Verse number 11. देवान् भावयतानेन. देवान् भावयतानेन. देवान् भावयतानेन. देवान् भावयतानेन. ते देवा भावयन्तु वः. ते देवा भावयन्तु वः. ते देवा भावयन्तु वः. देवान् भावयतानेन. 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 ते देवा भावयन्तु वः. परस्परं भावयन्तः. परस्परं भावयन्तः.
परस्परं भावयन्तः परस्परं भावयन्तः श्रेयः परं वाप्स्यत श्रेयः परं वाप्स्यत श्रेयः परं वाप्स्यत श्रेयः परं वाप्स्यत परस्परं भावयन्तः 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 श्रेयः परं वाप्स्यत देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परं वाप्स्यत देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परं वाप्स्यत देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परं वाप्स्यत देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परं वाप्स्यत वर्स नंबर 12 इष्टान् भोगानि वो देवा इष्टान् भोगानि वो देवा इष्टान् भोगानि वो देवा दास्यन्ते यज्ञ भाविताः दास्यन्ते यज्ञ भाविताः दास्यन्ते यज्ञ भाविताः दास्यन्ते यज्ञ भाविताः इष्टान् भोगानि वो देवा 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 दास्यन्ते यज्ञ भाविताः तेर्दत्तान् प्रदायेभ्यो तेर्दत्तान् प्रदायेभ्यो तेर्दत्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः यो भुङ्क्तेस्तेन एव सः यो भुङ्क्तेस्तेन एव सः यो भुङ्क्तेस्तेन एव सः तेर्दत्तान् प्रदायेभ्यो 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 यो भुङ्क्तेस्तेन एव सः इष्टान् भोगानि वो देवा दास्यन्ते यज्ञ भाविताः तेर्दत्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः इष्टान् भोगानि वो देवा
दास्यन्ते यज्ञभाविताः तेजदत्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः इष्टान् भोगानि वो देवा दास्यन्ते यज्ञभाविताः तेजदत्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः इष्टान् भोगानि वो देवा दास्यन्ते यज्ञभाविताः तेजदत्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः. Verse number 13. यज्ञशिष्टा शिनः सन्तो यज्ञशिष्टा शिनः सन्तो यज्ञशिष्टा शिनः सन्तो मुच्यन्ते सर्वकिल्बिषै मुच्यन्ते सर्वकिल्बिषै मुच्यन्ते सर्वकिल्बिषै मुच्यन्ते सर्वकिल्बिषै यज्ञशिष्टा शिनः सन्तो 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 मुच्यन्ते सर्वकिल्बिषै भुञ्जते ते त्वगं पापा भुञ्जते ते त्वगं पापा भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात् ये पचन्त्यात्मकारणात् ये पचन्त्यात्मकारणात् भुञ्जते ते त्वगं पापा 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 ये पचन्त्यात्मकारणात् यज्ञशिष्टा शिनः सन्तो मुच्यन्ते सर्वकिल्बिषै भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात् यज्ञशिष्टा शिनः सन्तो मुच्यन्ते सर्वकिल्बिषै भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात् यज्ञशिष्टा शिनः सन्तो मुच्यन्ते सर्वकिल्बिषै भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात् यज्ञशिष्टा शिनः सन्तो मुच्यन्ते सर्वकिल्बिषै भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात्. अन्नात् वर्स नंबर 14. अन्नात् भवन्ति भूतानि अन्नात् भवन्ति भूतानि अन्नात् भवन्ति भूतानि अन्नात् भवन्ति भूतानि पर्जन्यात् पर्जन्यात् संभव पर्जन्यात् अन्न संभवः पर्जन्यात् अन्न संभवः पर्जन्यात् अन्न संभवः अन्नात् भवन्ति भूतानि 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 पर्जन्यात् अन्न संभवः
अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः। अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः। अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः। यज्ञात् भवति पर्जन्यो। यज्ञात् भवति पर्जन्यो। यज्ञात् भवति पर्जन्यो। यज्ञात् भवति पर्जन्यो। यज्ञः कर्म समुद्भवः। यज्ञः कर्म समुद्भवः। यज्ञः कर्म समुद्भवः। यज्ञः कर्म समुद्भवः। यज्ञात् भवति पर्जन्यो। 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 यज्ञः कर्म समुद्भवः। अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः। यज्ञात् भवति पर्जन्यो। यज्ञः कर्म समुद्भवः। अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः। यज्ञात् भवति पर्जन्यो। यज्ञः कर्म समुद्भवः। अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः। यज्ञात् भवति पर्जन्यो। यज्ञः कर्म समुद्भवः। अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः। यज्ञात् भवति पर्जन्यो। यज्ञः कर्म समुद्भवः। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे।